हरिः ॐ सहस्रशीलेखा पुरुषः सहस्राक्षः सहस्रपात स भूमिवं सर्वतस्मिद्वात्यतिशदशाङ्गुलम् पुरुष एवेदकं सर्वं यद्भूतं यच्च भाव्यम् उदामृतत्वशेषानो जदन्नेनातिरोहति एतावानस्य महिमातो ज्यायाश्च पुरुषः पादोऽस्य विश्वाभूतानि त्रिपादस्य मृतं दिवे त्रिपादोर्ध्वोदयत्पुरुषः पादोऽस्य भवत् पुनः ततो विभङ्ग्यग्रामशासनानसने अभि ततो विराड जायत विराजो अधिपुरुषः स जातो अत्यर्चत पश्चात् भूमिमतो पुरः तस्माज्ज्ञा सर्वहुतः संवृतं वृषदाजम् पशुस्ता चक्रे वायव्यानारण्या ग्राम्या चले तस्माज्ज्ञा सर्वहुतरिचः सामानि जजिरे छन्दांसि जजिरे तस्माद्यजुस्मादजायत तस्मादश्वा अजायन्त येषो भयादतः गावो अजजिरे तस्मादस्माजात अजावयः तं जजम्ब हरिके प्रोक्षन् पुरुषं जातमग्रतः तेन देवा अयजन्त साध्यानि कयचरे तत्पुरुषं जददुः कथिता व्यकल्पयन् मुखं किमस्यासे किं बाहु किमूरुपादाश्चेते ब्राह्मणोऽसै मुखमासीत् बाहुराजन्यः त्रितः ऊरुतलस्याद्वैश्यः पद्व्याह्मं शूद्रो अजायत चन्द्रमा मनसो जात चक्षुः सूर्यो अजायत श्रोत्राद्वायु च प्राणश्च मुखादग्निरजायत नाभ्या आसीदन्तरिक्षगं शिष्णोऽध्यौः समवर्तत पद्भ्यां भूमिर्दिशः श्रोत्रा तथा लोकामकल्पयन् यद्गुरुवेण हविका देवादिजमतन्वत वसन्तोऽस्यासीदाजं ऋग्महिमः सरदभिः सप्तास्यासन् परिदयश्रेः सप्तसमिदः कृताः देवाजजं तन्वान अवदन् पुरुषं पशुम यज्ञेन यज्ञमयजन्त देवास्तानि धर्माणि प्रथमान्यासन्न ते हनाकं महिमानः सचन्द्रपूर्वे साध्यः सन्ति देवाः हरि ओम्।